سنيتي دروسن يدم إندرس نوجو باسكا أبي بريتد بجود دهد ناسنا سدربتا إندروجيتا هتم دهرم وحيلسيا برنيتجا بوربيرد برسستجا ناسيا كشيند بوتجا سكاجو برمى باغسيرجا تبرجا غاجتا سهنا برمادر مهي وميكس ورترهن بداد وجورسي قتدر سيجتا بجم لا يزيد وددرك راشت سمسنا نفلس بيرا بجزي برمانم برمى باغسن غير بسكاج مرقميم دوان دوهجي يسّ بشفاني غستا يورو جرمزوني نتبدا ويرسّ بردنا شهاها بدراني جددري بوجنا نام سجيبتي برهما جانا نتا تمتّى ستّ زوم باقندر باجانا نامبتي أهو مهسر بسّباها تمتواجه قراسي تجوبا نونم هتيتني فبيسو اسرو ديهوام دي بلربت بلربت وباجان انغس ربايان تجاجش مهتم دنم أبور بيرغربنو مهان انردني هتي بريدن تزاريا يا تبوتيرا بترهن مكشوجا بستماساتي تجانو هنهي رسم سرتين رتيتا مصماكينا بيجبنا جيري جشنو هتم دنم ييك يتمشتي كرشتينا بترشنه प्रतिर्जज्ञेर्षक्रतुः योग्रे धता विदासी चाभिरूति शिवस्सखा सत्वन्न इन्द्रमृणज धृष्वभद्रङ्गभस्त्यो रक्षो हत्याय मद्रिवः सा सहिष्ठा अभिस्पृशाः पत्रम् राजीणाम् युजम् सखायम् कीरिचोदनम् ब्रह्मवाहसमम् भुवे सहि विश्वानि पार्थी बाण्ये गोपसो निपत्यते निर्वाणस्तमो अद्धिगुः सनो निगद्भिरापेण कामम् वाजेभिरश्विभिः गोमद्भिर्गोपते ऋषज तद्वो राजसुते स च गुरुभूताय सत्त्वने संयज्ञवेन शाकिने नघावसुर्नियमते दानम् वाजस्य गोमतः यत्सीमुपस्रवद्गिराः उभित्सस्य प्रयुम्रजम् गोमन्तम् दस्युरागमत् शचीभिरपणो वरत् युमा उत्पासदक्रतोऽभिप्रणोनुभुर्गिराः इन्द्रवत्सन्नमातराः दूनासम् सख्येन्द्रपदूरशिवीरगव्यते अश्वो अश्वायते भव समन्दस्वाह्यन्धसौराधसे तन्वामहे न स्तोतारम् निदेकरः इमा उत्त्वा सुते सूते नक्षन्ते गिर्मणो गिराः मत्सङ्गा वानजेनवाः पुरुतमम् गुरूणाम् स्तोतॄणाम् विवाचि वाजेभिर्वाजयताम् अस्माकमिन्द्रभूतते स्तोमो वागिष्ठो अन्तमः अस्मान् राजे महेहीनो अधिबृहुः पाणीनाम् वर्षिष्ठे मूर्धन्यस्तात् पुरः कक्षो न गाङ्ग्यः
यस्य वायोरि भद्रवत् भद्रादादिस्सहस्रिणी सद्यो दाना यमं ग्रहते तत्सुनो विश्वे अर्यः सुदा गृणन्ति कारवाः भृगुं सहस्रसातमम् सूर्यम् सहस्रसातमम् त्वामिद्धि हवामहे सातावाजस्य कारवाः ृत्रेष्विन्द्रिम्नरत्वाम् काष्ठा सर्वदा सत्पन्नः चित्रवज्रहस्तधिष्णया महस्त बालो अद्रिवः गावस्वम् रच्छ विन्द्रसङ्गीरसत्रा वाजन्न जिज्ञुषे यः सत्राः विचर्षनिरिन्द्रन्तम् भूमहे भयम् सहस्रमुष्कतु वीणृन्न सत्पते भवाः समत्सु नो वृधे बाधचेतनान् वृषभेव मन्युना घृषौ नीलरिजीषम अस्माकम् भोज्य पिता वाः धने तनोष्वप्सु सूर्ये इन्द्रज्येष्ठम् नाभरङ्गोजिष्ठम् बपूरिस्रवाः येनेमे चित्रवज्रस्तरोदसी ओभेषु सि प्राः त्वामुग्रमवासे चर्षणी सहम् राजन् देवेषु भूमहे विश्वासुनो विधुरा विद्धनाव सौमित्रान् सुषहान् कृधि यदिनीन्द्रनाभूषेष्वानम् च कृष्टिषु यद्वा पञ्चक्षितीनाम् युम्नमाभरसत्रावस्वांस्या यद्वा दृक्षौ माघवम् दृह्या वाचने यत्पूर्वौ गच्छ वृष्ट्यम् अस्मभ्यम् तद्रीरिहिरम् विषाह्ये मित्रान् पृत्सु दुर्वमे इन्द्रत्रिधातु शरणम् त्रिवरोधम् स्वस्तिमत् छर्दिर्यच्छ मगमद्भ्यश्च मह्यम् जयापया दिद्युमेभ्यः एकम् यदा मनसा शत्रु माधभुराभिप्रघ्नन्ति धृष्ण्यास्मानो मघवन्निन्द्रगिर्वणस्तनूपान्दामो भव अधस्मानो वृधे भवेन्द्र नायम वायुधि यदन्तरिक्षे पदयम् दिवर्णिनो दिद्यवस्तिग्ममूर्धानः यत्र सूरासस्तन्वो वितम्बते प्रिया शर्म पितॄणाम् अथ स्मायच्छतन्वे एतने च शब्दिरचित्तम् यावयद्वेषाः इदिन्द्रसर्गे अर्वदश्चोदयासे महाधने असमने अध्वनिवृजिने सेना इव श्रवस्यतः सिन्धोरिव प्रवण आशुजायतो यदि क्लोशमनुष्वणि आयेव यो न वर्वे दत्यामीषि गृहीता बाह्मोर्गवि स्वादुष्किलायम् मधूमाम् उदायम् तीव्रः किलायम् रसवाम् उदायम् उदोन्वा अस्य पिवान् समिन्द्रन्न कश्चन सहसाभयेषु अयम् स्वादुदिहमधिष्ठासुरस्येन्द्रो वृत्रहत्ये ममाद ूणियश्चौत्ना संवरस्य विना भजिम् न वाच देह्यो ओहन् अयम् मे भीत उदीरति वाच मयमानीषामो सजीवाजीगः अयम् षडुर्वीरविनीतधीरोजाभ्यो भुवानम् कच्छारे अयम् स योपरिमाणम् पृथिव्या भस्मानम् दिवो अरेणोदयम् सः अजम् वीयूरम् दिशुषु प्रवत्सु सोमो राधारोर्वा अन्तरिक्षम् अजम् वीदच्चित्रदिशी कवन्नः शुक्रसत्मना मुरसामणीके
अजम्भान्महतास्कम्भनेनोद्यामस्तभ्राद्वृषभो मरुत्वान् दृषद्दीपकलशे सोममिन्द्रवृत्रः सूरसमदे मधूनाम् मार्झन्दिने सवनामृषस्वरजिष्ठानो रजिमस्मासु धेहि इन्द्रप्रणः पुरजेतेव पश्य प्रणो नय प्रधानम् वस्य अच्छ भवासु पारो अयि पारजो न भवासु नीति ऋतवामनीतिः उरुन्नो लोकमनुनेषु विद्वान् सर्वज्योतिरभयम् स्वस्ति ऋष्वाद इन्द्रश्च वीरस्य बाहूस्थेयामशरणा बृहन्ताः वरिष्ठेन इन्द्रबन्धुवे धावयिष्ठयोः सदा भन्नस्वयोरा इषमावक्षीराम् वरिष्ठाम् मानस्तारीन्मघवन् राजो अर्यः इन्द्रमृणमह्यम् जीवादोमिच्छचोदयधियमया सोमधाराम् यत्किञ्चाहम् त्वायुरिदम् वदामि तज्जूरस्व कृधिमा देवमन्तम् त्रातारमिन्द्रमपिता रमिन्द्रम् भवे हवे सुभवम् सुरमिन्द्रम् वयामि शक्रम् पूर्वभूतमिन्द्रम् स्वस्ति नो मघवाधात्विन्द्राः इन्द्रः सुत्रमास्वभाङ्कवो विश्वमृणीको भवतु विश्ववेदाः बाधताम् त्वेषो अभयम् कृणोतु सुवीर्यस्य वदयस्याम तस्य भजम् सुमतौ यज्ञियस्यापि भद्रे सोमनसे स्याम स्वभागिन्द्रो अस्मे आराचिद्वेषः स न तर्यूयोतु अपत्ये इन्द्रप्रवतो नोर्मिर्गिरो ब्रह्माणि नियुतो धवन्ते गुरुनराधस्वना गुरोऽन्यपो गावज्रञ्जुवशेषमिन्दूरे कयीम् सवत्कप्रेणाक्रो यजाते यदुग्रमिन्मघवा विश्वावेद् पादाविरप्रहन्नन्यमन्यम् कृणोति पूर्वमपरम् सचीभिः शृङ्गे वीरमुग्रमुग्रन्दभाजन्नन्यमन्यमदिने नीयमानः एधमानद्विरुभयः स राजाचोष्पूजते विषलिङ्गा मनुष्यान् परा पूर्वेणाम् सख्या विनक्तिभिधत्तूरानो अपरेभिरेति अनानुभूतिरवधोन्बालः पूर्वीरिन्द्रः शरदस्तर्दरीति रूपम् रूपम् प्रतिरूपोपभूपदस्य रूपम् प्रतिलक्षणाय इन्द्रो वाजाभिः पुरुरूपयीयते युक्ताह्यस्य नयः सदादश जानो हरितारथे भूरित्वक्टे कदाजति को विश्वार्जुनः पक्ष आसत उदासीनेषु सूरिषु अगम् ज्योतिक्षेत्रमायन्मदेव गुर्वी सति भूमिरम्भूरणाभूत् बृहस्पते प्रतीकित्सागमिष्ठा विच्छासते च रित्रैन्द्रमन्थाम् दिवे दिवे सदृशीरण्यमर्धम् कृष्णासेधतपसद्मनोजाः अयम् राजा वृषभो वस्त्रयन्तो दव्राजे भर्जिनम् संवारम् च प्रस्तोक इन्दुराधसस्त इन्द्रदशकोशयीर्दश भाजिनोदात् दिनोदासादधिषिक्वस्य राधः स्वाम्भरम् वसु प्रत्यग्रहीष्म दशास्वान् दशकोशान् दशवस्त्राधिभोजन दशो हिरण्यपिण्डान् दिवो दासादसालिषम् दशरथान् वृष्टिमतः शरम् गा अथर्वभ्यः
अश्वथः पाजवेदात् वज्राजो विश्वजन्यम् दधानान् भरद्वाजान् सार्जयो अभ्यायष्ट वनस्पतेभिर्भवम् गोहि भूयास्मत्सका प्रचरणः सुवीरः गोभिः सन्नद्धो असि वीरयस्वास्थाता ते जयतु जेत्वानि दिवस्पृथिव्याः पर्योजमुद्भृतम् वनस्पतिभ्यः पर्याभृतम् सः अपामोज्वानम् बलिगोभिरावृतमिन्द्रस्य वज्रम् भविषारथम् यज इन्द्रस्य वज्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः श्रीमान्नोऽव्यजाजिञ्जुषानो देवरथ प्रतिहव्याग्रेभाय उपश्वासदपृथिवी उनद्याम् पूर्वत्रा ते मनुताम् विष्टीतम् जगत् सन्दृभे सजूरिन्द्रेण देवैर्दूराद्दवीयो अपसेध शत्रून् आक्रम्बरबलमोजो नाधानिष्टनिहितुविता बाधमानः अपप्रोधदुन्दुभे दुच्छ्राजित इन्द्रस्य मुष्टिलसि वीरयस्व आमूलज प्रत्यावर्तयेमाह्केतुमद्दुन्दुभिर्वावजीति समस्वर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु भद्रम् नो अपि वातयमनाः हरिः यज्ञायज्ञावो अग्नये गिरागिराजरक्षसे प्रभयमृतम् जातवे रसम् प्रियम् मित्रम् नृणम् ऊर्जोरपादम् सहिनायमस्मजर्दासे महव्यदादये भुवद्वाजेष्वपिता भुवद्वृथ उदत्रातमूना पृषाह्यग्ने अजरो महान् विभास्यजुषा अजस्रेण सोजुषासोऽसु तच्छुते सुधीरिभिः सुधीरिः ममो देवाञ्जजसि यक्ष्या निषत्तवक्रत्वोदधंसना अर्वाचस्येरा स्ववाजोदवम् स यमापो अद्रजोपना गर्भमृतस्य विप्रति सहसाजोपसितो जाजते पृथिव्याधिसानवि आयः पप्रौ भानुमारोदसी मुखे धूमेन धावते दिवि बृहद्भिरग्ने अर्चिभिः शुक्रेण देवसोतिरा भरद्वाजे समिधानो यभिष्टदेवन्न शुक्रदीदिः ज्वत्पावगदीदिः विश्वासाङ्ग्रवजर्विषामसित्तमग्ने मानुषीणाम् शतम् पूर्भिर्यविष्टपाह्यम् हसस्वमेद्धारम् शतम् जिवास्तोतृभ्यो ये च ददति त्वन्नश्चित्रभूत्यावसो राधाम् श्रियोदय अस्य गायस्त्वमग्ने रचिरसि विदा गाधम् तुते तृणाः परिषीतो नन्दनायम् पत्रभिष्टमदब्धैरप्रायुत्वभिः अग्नेहेनांसि देव्यायोधिनो देवानिह्वरांसि च आशयायस्य भद्रुभाम् वेणुमयध्वमुपनव्यसावचाः सृजध्वमनवस्फुराम् या श्रद्धायमारुदायस्वभानवे श्रवो मृत्युदुक्षत
यावेलीके मरुतां तुरानांजा सुम्मेरे बजावरी फलद्वाजावधुक्षतद्विता देवं च विश्वदोहसमिषं च विश्वभोजसं तं मलिन्द्रन्न शुक्रधुं वरुणमिव मालिनम् अर्यमनन्न मन्द्रम् सुरप्रभोजसंवृष्टम् नस्तूष आदिशे वेदम् सद्धो न मारुतम् तु विश्वन्य नर्वाणम् पूषणम् संयथा सदा संसहस्राकारीरश्चर्षणेभ्याम् आविर्गूढा वसूकरत् सुवेदा नो वसूकरत् आमापूषन्नुपद्रवसंसीषन्नुते अपि कर्म आधे अथा अर्यो अरातयः माताकम्बीरमुद्रो वनस्पतिमसीर्विहिनीन सह मोतसूरो अह देवाचनग्रीवा दधदेवे गृदेविगते विकमस्तु सख्यम् अच्छिद्रस्य दधन्वतः सुपूर्णस्य दधन्वतः परोहिमत्यैरसि समो देवैरुतश्रिया अभिक्षपूषम् मृदनासुनस्त्वमवा नूनम् यथा पुरा वामी वामस्य धूतयः प्रणीतयस्तु सुमृता देवस्य वामरुतो मर्त्यस्य वेजानस्य प्रयज्ञवः सद्यश्चिद्यस्य च कृतिः परिद्याम् देवो नैति सूर्याः वेदम् समो दधिरे नाम यज्ञियम् मरुतो वृत्रहंसभो ज्येष्ठम् वृत्रहंसवः सकृद्धद्यौरजायत सकृद्भूमिरजायत पृश्न्या दुग्धम् सकृत्वयस्तदन्यो नानुजायते सूक्ताम् देतॄणान्यग्रावर्ण्ये बोधकेऽपि वा यस्तृणैरध्ययनम् सदधीतम् सृणानि भवते भव वापी कूपदरागालाम् समुद्रम् गच्छस्वाहा सुषेचनम् सुम्रदम् नव्यसीभिर्गेर्भिर्मित्रावरूणासुम् नयन्ताः ृवन्तुदक्षत्रासो वरुणो मित्रो अग्निः विशो विषयीड्यमध्वरेष्वदृत्तक्रतुरमरञ्जुमत्योः दिवस्योरमग्निज्ञस्य केतुमरुणम् यदध्यै अरुणस्य दुहितराविरूपे स्त्रिभिरन्यापि विशेषूरो अन्या निजस्तुरा विचरन्ति शाभके मन्मश्रुतम् नक्षतविच्यमाने प्रभाजुमच्छा बृहतीम नीला बृहद्रयम् विश्ववारम् रथप्राम् दुरद्यामाविः पत्यमानः कविः कविमि यक्षसि प्रयज्यो समेव पुच्छदयश्विनोर्योरसो विरुक्मान्मनसायुजानः येन नराणा सत्येष यध्यै भक्तिर्याधस्तनया यत्मने च पर्जन्यमादारिणभा पृथिव्याः पुरीराणि जिन्वतमप्यानि सत्यश्रुतग्रवयोगस्य गीर्भिर्जगदस्थादर्जगता कृणुध्वम् पायीरवी कन्या चित्रायुः सरस्वती वीरपत्नीधियम् धात् गुणाभिरच्छिद्रम् शरणम् सजोषादुराधरणम् गृणते शर्मयम् सत् पशस्पदः परीपतिम् वचस्यारामेण कृतो अभ्यानलर्कम् स नो रासश्चुरुधश्चन्द्राग्राधियम् धियम् शेषधा विप्रपूषा प्रथमवारम् यशसम्
प्रजोधाम सुपानिम देवं सुगवस्ति नृभ्वम् होता यक्षद्य जगम् पस्त्यानामद्भिस्तुष्टारम् सुगमम् विभावा भुवयस्य पितरम् गीर्भिराभिरुद्रम् दिवा बद्धया रुद्रमत्तौ बृहन्तमेषमजरम् सुषम् न पृथग्भुवेम कविने शिदासाः आयुबालः कवयो यज्ञिया सोमरुतो गन्तगृहोपरस्याम् अचित्रम् सिद्धिन्द्रचारुदन्त इच्छालक्षम् तोमलवाङ्गिरस्वत् प्रभीराय प्रतपसे दुराजाजायूचेव पशुलक्षिणस्तम् स विस्मृशति तन्मिश्रुतस्य स्त्रिभिर्ननाकम् वदनस्य विपाः योजांसि विनमे पार्थिवानि स्त्रिश्चिद्दुष्टर्मन वे बाधिताय तस्य ते शर्मन्नुपदद्यमाने राजामदेव तन्वातनाय तन्नो यद्बुद्ध्यो अद्भिरर्कैस्तत्पर्व तत्तत्सवितासनोधात् ततोषधीभिरभिरातिषाचो भगः पुरन्धर्जन्मधप्रराजे नूनो रयिम् रथ्यम् दर्शनि प्राम्पूर्वीरम् मारुतस्य गोपाम् क्षयम् दाताचरम् येन स्मृतो अदेवीरभिचक्रमामविषादेवीरभ्या अस्नवा उवेको देवीमदीतिम् नमोऽभिर्वणीकाय वरुणम् मित्रमग्निम् अभिक्षरामर्यमाणम् सुसेवम् प्रातृम् देवान्सविकारम् भरम् च सुज्योतिषः सूर्यदक्षविदृणनाकास्ते सुमहोभिः देवान् ियन्मानो यदा सत्या सर्वम् दोयजता अग्निजिह्वाः उदद्या वा पृथिवी क्षत्रमुरुद्रोदशीशरणम् सुषुम् मे महस्करथो परि भोजसा नोऽस्मे क्षयायणे अनेहः आनो रुद्रस्य सूनवो नन्दामद्याहूता सोमसवो धृष्टाः यदीमद्भेमहतिवाधितासो बाधे मरुतो अन्वामदेवान् निर्मक्षयेषु रोदीनु देवीषु शक्तिपूषा अभ्यर्थयज्वा श्रुत्वा मम मरुतो यध्वया च भूमा रेजन्ते अध्वानि प्रवृत्ते अभित्यम् वीरम् गिर्वाण समर्चेन्द्रम् ब्रह्मणाजरिधर्मवेन श्रवदुद्धमुपाचस्तवानोरा सद्वाजाम् उपमहो गृह्णानः ओमानमापोमानुषेदमृक्तम् धाततोकायतनयाय संयोः यूयम् निष्ठाभिरजो मातृतमा विश्वस्य स्थातुर्जगतो जनित्रीः आमो देवस्य विदात्रायमानो हिरण्यपानिर्यजतो जगम्यात् यो तत्र वाङ्कुशतो न प्रतीकम् योर्नुते दासुषे भार्याणि उदत्तम् सूरो दहतो नो अद्या देवान्नस्मिन्नध्यरेव वृत्याः श्याम् देशरविद्रातौ तव श्यामग्नेव सासुवीराः उदत्यामेवमायज्ञातम् न सत्याधीभिर्युवमङ्गविप्रा अत्रिन्नमहस्तमसोमुक्तम् दूर्वदम् न राजुलितादभीगे तेनो राजो
ज्युमतो वाजवतो दातारो भूतनिर्वसः पुरुक्षो दशस्यन्तो दिव्याः पार्थिवासो भोजाताप्या मृणता च देवाः तेनो रुद्रः सरस्वती सजो रामे लक्ष्मन्तो विष्णुर्मृणन्तु भाजोः रिपुषा जो दैव्यो विधाता पर्जन्यापाता विप्यता विषम् उदस्य देवस्य पिता भगो नोपान्नपादपदुदानुपप्लीः त्वष्टा देवेभिर्जनीभिः सजो राज्ञोर्देवेभिः पृथिवी च मुद्रैः उदोहिर्बुद्ध्यश्रुणोत्वजेकापात्पृथिवी स मुद्रः विश्वे देवारृतावृधोहुपानास्तुता मन्द्राः कविशस्ता भवन्तु एवानपातो ममतस्य धीर्भरद्वाजा अभ्यर्थ्यन्त्यर्कैः नुदासो वसवो दृष्टा विश्वे सुदासो भूताय जत्राः उदत्यश्चक्षर्महि मित्रयोरा ये प्रियं वरुणयोरदब्धम् विदस्य शुचिदर्शदानीरम् रुक्मो न दिव उदीताव्ययोर् वेदयस्त्रीणि विदधान्येषाम् देवानाम् जन्म सर्वराजविप्राः ऋजुमर्तेषु वृजुना च पश्यन्नभिचष्टे सूरो अर्यजेवान् स्तुषपो गो महृतस्य गोपालदीतिम् मित्रम् वरुणम् सुजातान् अर्यमनम् भगवदब्धदीतीरच्छा भोजे स धन्यः पावकान् त्रिशातसत्पातीन्द्रदब्धान् महोराज्ञः सुपसनस्य दातॄन् यूनः सुक्षत्रान् क्षयतो शिवो नृणादित्यान् याम्यीजिन्दुभोजु पृथिवीमादरध्रुरग्ने भ्रातर्वसवो मृणदानः विश्वादित्यादिते सजोषा अस्मभ्यम् सर्व बहुलम् वियन्त मानोराय सख्ये समस्मासायते रीरथताय जत्राः यूयम् यष्ठा रथ्यो नस्तनूनाम् यूयम् दक्षस्य वचासो बभूव मा भयेनो अन्यकृतम् भुजे ममादत्कर्मवसभो यच्च यद्भे विश्वस्य हि क्षयाथ विश्वदेवा स्वयम् रिपुस्तन्वम् वीरिष्ट न मयुग्रम् न महावीभासे नमो दाधारपृथिवी सुभद्याम् नमो देवेभ्यो नम ईतजेषाम् कृतम् सिदे नो नमसा वीभासे ऋतस्य वो रथ्यः पूतदक्षा ऋतस्य परश्च रथो अलब्धान् नमोऽभिरुचक्षसो नृन्विश्वान्वान मे महोजयजत्राः ते हि श्रेष्ठवर्चसस्तभूनस्थिरो विश्वानिर्मिता नयन्ति सुक्षत्रासो वरो नो मित्रो अग्निर्वृतधीतयो भग्मराज सत्याः पृथिवी क्षामवर्धन् भूषा भगो अदिजिः पञ्चजनाः सुधर्मानस्वसु नीचावन्दुनस्सुत्रात्रासु गोपाः नूरद्मानम् दिव्यन्नम् श्रीदेवा भारद्वाजस्सु मदीया दिहोता आसानेभिर्यजमानो विजेधैर्देवानाम् जन्मवसुजुर्वावन्द अपत्यम् मृजिनम् रिवम् सेनमग्ने दुराध्यम् नविष्टमस्य सत्पदे कृधि सुराम् रावालः सोमनोहिकम् सखित्वनाय वा वसुः जहीन्
अत्रिणम् पलिन्द्रगाहिरः यूयम् निष्ठा सुजानभलिन्द्रज्येष्ठा अभिद्यावः कर्ता नो अध्वन्ना सुगम् गोपा अमा अभिबन्धामगन्महि स्वस्तिगामानेहसम् येन विश्वाः परिद्विषो मृणक्ति विन्ददेवसु न लद्दिवालपृथिव्यानो मन्येन यज्ञेन नोत समीभिराभिः उद्यन्तुनम् शुभ्वा अपर्वता सोनीयरामदियाजस्य यष्टा अजीवायुरमरुतोमन्यते नो ब्रह्म वायः क्रियमानन्निमित्सात् तपोंषितस्मै विजिनानि सन्तु ब्रह्मद्विषमभितम् सोदरुद्यौः किमङ्गत्वा ब्रह्मण सोमगोपाम् किमङ्गत्वाहुरभिषस्तिपान्नाः किमङ्गलः पश्यसि निद्यमानान् ब्रह्मद्विषेतपूरिम् भेदिमस्य अवन्तुमाहुरसोजायमाना अवन्तु मा सिन्धभक्तिन्दमानाः अवन्तु मा पर्वदासो ध्रुवासो वन्तु मा पितरो देवहूतौ विश्वदानीम् सुमनसस्यामपश्ये मनुसूर्यमुच्चरन्तम् तथा करत्वसूपजर्भसूनाम् देवाम् ओहानो वसागमिष्ठः इन्द्रोरे दृष्टमवसागमिष्ठः सरस्वती सिन्धुभिपिन्वमाना पर्जन्यो नवोषधीधर्मयोभुरग्निः सुसंसः सुगमः पितेव विश्वे देवासागतसुहृदामजिमम् भवम् एनम् बर्हिर्निषीदत यो वो देवाभृतस्नूना हव्येन प्रतिभूषति तम् विश्व उपागच्छस उपानसूनभोगिरश्रण्वन्त्वमृतस्य सुमलीका भवन्तु नः विश्वे देवावृतावृतभिर्भवनश्रुताः जुषन्ताङ्गजम्पयाः स्तोत्रमिन्द्रामरुद्गणस्तुष्ट्रेमा मित्रो अर्यमा इमा हव्याजूषन्तनः इमन्नो अग्ने अध्वरम् होतर्वजुनसोजज चिकित्वान्दै व्यञ्जनम् विश्वे देवाश्रुणुते मन्द्रवम् मेजे अन्तरिक्षे य उपद्यभिष्ट ये अग्निजिह्वा भुतभाजत्रा आरध्यास्मिन् हरिमादयध्वम् विश्वे देवा मम शृण्वन्तु यज्ञिया उभे रोदसि अपान्नपाचमन्म मा भोपचांसि परिचक्षानि वोचम् शृण्वेष्विद्धो अन्त मामदेव एके सद्मा महिनो अयि माया दिवो जग्निरे अपासधस्थे ते अस्मभ्यमिषजे विश्वमायोक्षपुस्रावरिवस्यन्तु देवाः अग्निभर्जन्यावतम् धियम् मेऽस्मिन् हवे सुहवा सुष्टुतिम् नाः इलामन्यो जनजद्गर्भमन्यः प्रजापतीरिषाधत्तमस्मे स्थीर्णे बर्हिणि समिधाने अग्नौ सूक्तेन महानमसा विवासे अस्मिन्नो अद्य विदधे यजत्रा विश्वे देवा हविषीमादयध्वम्